संभाषणं कुरु हे तित्तिकारा तित्तिकारा तित्ते तित्तित्ते तित्ते तित्तित्तं तित्ते तित्तित्तं संस्कृतेन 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 भाषणं कुरु संभाषणं कुरु हे तित्तिकारा तित्तिकारा तित्ते तित्तित्ते तित्ते तित्तित्तं तित्ते तित्तित्तं मधुरा भाषा सरला भाषा मधुरा भाषा सरला भाषा मम भाषा तव भाषा ठाकुर भाषा महीना भाषा मातुर भाषा पितुर भाषा ग्राम भाषा नगर भाषा नाम भाषा जाना नहीं ये તમારા મનમાં રહી ગયું બરાબર તો હવે છેલ્લે પરીક્ષા થશે બરાબર હાજી તો આ આપણે જે છે ને એ ખૂબ ધ્યાન રાખવાનું આટલું સંસ્કૃત બોલ્યા એટલે ધીરે ધીરે આપણે વધુ આપણે આગળ વધશું હા ચલો હવે બોલો અસ્તિ નાસ્તિ અસ્તિ नास्ति किमपि नास्ति नास्ति अरे हाँ अस्ति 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 बोलो अस्ति नास्ति नास्ति अस्ति अस्ति नास्ति धनं धनं अस्ति नास्ति न नृत्यं करोमि हसति नृत्यं करोमि तर्हि हसति अस्तु मृदुला मुकुन्द मुकुन्दस्य अम्बा अम्बायाः जननी जनन्यः पुत्र पुत्रस्य मित्र काशीं गच्छति मृदुला मुकुन्द मुकुन्दस्य अम्बा अम्बायाः जननी जनन्यः पुत्र पुत्रस्य मित्र मित्रस्य सुनक काशीं गच्छति मृदुला मुकुन्द मुकुन्दस्य अम्बा अम्बायाः जननी जनन्यः पुत्र पुत्रस्य मित्र सुनकस्य गुच्छ काशीं गच्छति अम्बायाः जननी जनन्यः पुत्र पुत्रस्य मित्र मित्रस्य सुनक सुनकस्य गुच्छ काशीं गच्छति मृदुला मुकुन्द मृदुला मुकुन्द मुकुन्दस्य अम्बा अम्बायाः जननी जनन्यः पुत्र पुत्रस्य मित्र मित्रस्य सुनक હું વાંચું છું સાચું બોલો માતાને દેવ માનો પિતાને દેવ માનો અતિથિને દેવ માનો રાષ્ટ્રને દેવ માનો સત્યનો વિજય થાય છે વિદ્યા આભાર विद्या विनयने शोभते આભાર धन्यवाद जो विदिशा नानादरवास्ति अहं तावकिम् इमां धियं न वेद चित्तवृत्तयः खलु विचित्ररूपाः परं भवदापदं विचिन्त्य इत्या आदयः मम चेतः प्रसक्तं वृजन् यत् इयं दशा द्विषनिमित्ता ततः मे मनः सामुलाङ्गमुदयतीव परे अपरिसित वीरसम्पदां मानिनां पराभवापि उत्सवैव विहाय शान्तिं
छन्दैः वराय विद्विषां व्रजन्ति शत्रुनदुय निष्पृहा समेन सिद्धिं मुनयो नववृता पुरःसरा ताम्बतां यशोदना शूदुःसहं प्राप्य निकारं विदृशं भवावृताश्चेत् हि अधिकुर्वते रतिं निराश्रया हन्तहता मनश्रिता अधं क्षमामेव निरस्ति विक्रमश्चिराय पर्येषि शुकस्य साधनं विहाय लक्ष्मीपतिलक्ष्मं कारुण्यं जटाधर सज्जुतिः पावकम्। भाषा संस्कृत, त्वं भाषा संस्कृत, अस्माकं भाषा संस्कृत, दैव भाषा संस्कृत, ऋषीणां मुनीनां च भाषा संस्कृत। अस्मिन् संस्कृत दिनोत्सवस्य आयोजने उपस्थित मनीषा भगिनी, निखिल आचार्य અને आचार्य अखिलेश व्यस्त कालेपि अत्र समागत तेषाम् आभारभारं वहामि। अस्य उत्सवस्य प्रेरक मार्गदर्शक तथा अस्य विद्यालयस्य आचार्य महोदय विपुलगिरि गोस्वामी जी आभारभारं वहामि। सहयोगिनीय शिक्षिका भगिनी हेमलता भगिनी, निकिता भगिनी तथा रीना भगिनी एतासां सर्वेषां अस्मिन् कार्यक्रमान्ते आभारं प्रदामि। जयतु संस्कृतं, वदतु संस्कृतं, जयतु भारतम्।